संक्रमणं संक्रमणं संस्कृत संक्रमणं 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 संस्कृत संक्रमणं। वंदे संस्कृत मातरम्। सर्वेभ्यः सुप्रभातम्। स्वस्ति श्री शार्वरी कार्तिकशुक्लदशम्याः मंगलवासरस्य तदनु 20-उत्तर-द्विसहस्रवर्षस्य नवंबर् 24 दिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। इयं संस्कृतभारती तेलङ्गाना। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका जाह्नवी पुलवर्ति। वार्ता संपादकः श्री सामलमोहनवर्यः। अद्यतनवार्ताः। अमेरिका फाइजर कर्मागारः करोना निवारकसूचिकामेकां विनिर्मीय अनुमतिनिमित्तं प्रतीक्षते। एतदर्थम् अमेरिका सर्वकारः डिसेम्बर् 10 दिनाङ्के समावेशं सञ्चाल्य निर्णयं स्वीकरिष्यति। यदि अनुमतिः प्राप्यते तर्हि अमेरिकायां विद्यमानेभ्यः सर्वप्रजाभ्यः डिसेम्बर् मासस्य 11 अथवा 12 दिनाङ्के एव करोना निवारकसूचिका प्रदानं भविष्यति। भारतस्य राजधानी देहल्यां करोना अतिव्याप्तेः कारणात् शीताकालसंसदसमावेशान् विलम्बयितुं केन्द्रसर्वकारः निर्णयं स्व्यकरोत्। इमान् शीताकालसंसदसमावेशान् विलम्बयित्वा आगामि जनवरी मासान्ते सञ्चालयितुम् अवकाशः अस्ति। एतैः सह अर्थसङ्कल्पसमावेशान् अर्थात् बड्जेट् समावेशान् अपि सञ्चाल्य यथापूर्ववत् फेब्रवरी 1 दिनाङ्के एव अर्थसङ्कल्पं प्राकटयिष्यति। आयुर्वेदे स्नातकोन्नतविद्याम् अर्थात् PG समापितेभ्यः वैद्येभ्यः ग्रन्थिनिष्कासन, दन्त, नेत्र, नासिका इत्यादीनां शस्त्रचिकित्साः पाठयित्वा स्वीयवैद्यालयेषु एव कर्तुम् अवकाशं परिकल्पनाय केन्द्रसर्वकारः निर्णयं स्व्यकरोत्। किन्तु भारतवैद्यसङ्घः एतस्मिन् विषये विरोधं प्राकटयत्। विजयवाटिकायाः इन्द्रकीलाद्रिपर्वते भक्तैः भवानीमण्डलदीक्षाः स्वीकरणकार्यक्रमः अस्य मासस्य 25 दिनाङ्कतः 30 पर्यन्तं सञ्चालयिष्यामः इति ईओ सुरेश बाबू वर्यः समसूचयत्। दीक्षाः स्वीक्रियमाणाः भक्ताः अवश्यं करोना नियमान् अनुपालयेयुरिति च अवोचत्। ह्यः आन्ध्रप्रदेशस्य मुख्यमन्त्री श्रीमान् जगन्मोहन रेड्डी महोदयः प्रजापरिवहनयानेषु महिलानां संरक्षणाय विनूतनाम् अभयं नाम्नीं परियोजनाम् आरब्धवान्। प्रथमप्रक्रियायां विशाखपट्टने 1000 आटोयानेषु पानिक् पिञ्जान् अर्थात् बटन्स् संस्थापयत्। आगामिवर्षस्य नवंबर् मासाभ्यन्तरे 100,000 आटोयानेषु संस्थापनाय सर्वकारः प्रयतते। अग्रे ऊबर्, ओला, ट्याक्सी इत्यादिषु अपि संस्थापनाय जगन्वर्यः विचिन्तयति। गंगासागरे ह्यः अभिभूत वायुगुण्डम् आगामि 24 घण्टासु झञ्झावातः अर्थात् तूफान् इव परिवर्तितुम् अवकाशः अस्ति। एतस्य निवर् नामक झञ्झावातस्य कारणात् आगामि दिनत्रयं यावत् कोस्तान्ध्रा, रायलसीमा प्रान्तद्वये अपि अतिवृष्टेः सम्भावना तथैव 45-60 किलोमीटर् वेगेन वायुप्रसारः भवितुमर्हति। मत्स्यकाराः सागरे मृगयार्थं न गच्छेयुरिति च राष्ट्रीयविपत्निर्वहणशाखा समसूचयत्। तेलुगुराज्यद्वये अपि ह्यः तुङ्गभद्रानद्याः पुष्करेषु भक्ताः अधिकसङ्ख्यया भागं गृहीत्वा पुष्करस्नानमाचरन्। सर्वकारः भक्तैः सर्वविधकरोनानियमान् अनुपालनं कारयन् पुष्कराणि निर्वहति। किन्तु कर्नूल् जनपदस्य कौतालं मण्डलं मेलिगनूरु ग्रामे एस्ऐ महोदयेन सह 4 आरक्षकेभ्यः करोना धनात्मकमागते सति अन्ये च सर्वे अधिकारिणः भयं प्राप्नुवन्तः सन्ति।
तेलङ्गाणायां डिसेम्बर् प्रथमदिनाङ्कात् एव JNTU विश्वविद्यालयस्य परिधौ सर्वविध बीटेक् कलाशालासु प्रथमवर्षीयछात्रेभ्यः कक्षाः प्रारप्स्यामहे इति JNTUH विश्वविद्यालयस्य रजिस्ट्रार् हुसेन् महोदयः समसूचयत्। प्रायः 8 मासानन्तरं तेलङ्गाणासर्वकारः अनुमतिप्रदानकारणात् अद्य तेलङ्गाणायां सर्वत्र चलनचित्रमन्दिराणि आरभ्यन्ते। केवलं 50% आसनानि प्रपूर्य एव सञ्चालयितुम् अवकाशः अस्ति। सञ्चालकाः वीक्षकाः च अवश्यं करोनानियमान् अनुपालयेयुः। मन्दिरेषु वातानुकूलयन्त्राणां वायोः तापमानः 24 तः 30 डिग्री सेल्सियस् मध्ये एव भवेदिति आदेशः। इति वार्ताः। अद्यतनं सुभाषितम्। श्रोतव्यो श्रुतिवाक्येभ्यः मन्तव्यश्चोपपत्तिभिः मत्वा तु सततं ध्येयम् एते दर्शनहेतवः। अर्थात् वेदवाक्येभ्यः श्रुत्वा उपनिषद्भ्यः बुद्धये आकलय तस्मिन् विषये एव सर्वदा ध्यानमग्नः सन् यः तिष्ठति तस्मै एव आत्मनः साक्षात्कारः भवति। अस्तु, श्वः प्रभाते नूतनवार्ताभिः सह पुनर्मेलिष्यामः। तावत्पर्यन्तं मङ्गलं भवतु। धन्यवादाः। पाठयेम संस्कृतं जगति सर्वमानवान्।